गणपतीचं वक्रतुंड महाकायं सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। घटपुत्र गणपत्यादि द्वाविंश देवताभ्यः तां स्त्रीं स्थिरो भव। लम्बोदराय विद्महे वक्रतुण्डाय धीमहि तन्मदन्तिं प्रचोदयात्। नमो गणेश विघ्नेश गिरिजानन्दनं प्रभु मम विघ्न नियन्त्यासु सर्वसिद्धि ततो भव। घटपुत्र गणपत्यादि द्वाविंश देवताभ्यः तां स्त्रीं स्थिरो भव। বিয়া তো। হুম। হুম। ଅଣେଇବୁନୁ, ଢାଳି ହେଇଯିବ। ଏ କଥା କଥା। विष्णु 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 गंगा नद्याः सरितोसरवा समुद्रास्तं संग्रास्या यान्तु यजमानस्य दुरितक्षयकारिकाः। विष्णु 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 गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधि भव। कुरुक्षेत्र गया गङ्गा प्रभास पुष्कराणि च एतानि पूर्णतीर्थानि श्रीमन् श्री सत्यनारायण भट्टारकाय। गुणे नारायण रुद्र अम्बिके भास्करे तथा ভিন্ন ভিন্ন ন কর্তব্যম পঞ্চদেবতাভ্য ষোড়শোপচার কেন চলে ধারে ষোড়শোপচার পূজা সংকল্প কৃপয়। বিষ্ণু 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 শুক্লাম্বরধর বিষ্ণু শশিবর্ণ চতুর্ভুজ কল্যাণম যত্র জায়তে পুরুষোত্তম। চক্র গদা।